श्री शिवाय नमः। श्री शिव सहस्रनाम स्तोत्रम्। अस्य श्री शिव सहस्रनाम स्तोत्र मन्त्रस्य नारायण ऋषि श्री शिवो देवता अनुष्टुप् छन्दा श्री शिवो बीजं गौरी शक्ति श्री शिव प्रीत्यर्थं जपे विनियोगा। ध्यानं ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरावीतिहस्तं प्रसन्नं पद्मासीनं समन्ताते स्तुतं मर्गणैर्व्याघ्रकृतिं वसानं विश्ववान्द्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। वासुदेव उवाच तथा सा प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलि प्राविप्रश्नाम संग्रामादिता। उपमन्योर्वाच ब्रह्म प्रोक्तैर्ऋषिर्प्रोक्तैर्वेद वेदाङ्ग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहतैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदे कृतात्मना यथोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं सर्ग्यं सर्वभूतहितं शुभम्। श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यस्तत् परमं ब्रह्म ब्रह्म प्रोक्तं सनातनम्। वक्षे यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवं देवं भक्तस्तं परमेश्वरम्। तेन ते श्रावयिष्यामि यत् तद् ब्रह्म सनातनम्। न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित्। युक्तेनामपि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते। कस्तस्य शक्नुयात् वक्तुं गुणान् कात्सर्येण माधव। किं तु देवस्य महता संक्षिप्तार्थपदाक्षरम्। शक्तिस्तच्चरितं वक्षे प्रसादात् तस्य धीमता अप्राप्य तु ततो अनुज्ञां न शक्या स्तोतुमीश्वरा। यदा तेनाभ्यनुज्ञाता स्तुतो वै सा तदा मया अनादिनिधनस्याहं जगद्योनिर्महात्मना। नाम्नां कञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिना। वरदस्य वरेण्यस्य विश्वरूपस्य धीमता। शृणु नाम्नां संचयं कृष्ण यदुक्तं पद्मयोनिना दशनाम सहस्राणि यान्याः प्रपितामह तानि निर्मथ्यन्मनसा दध्नो घृतमिवोद्धृतं गिरेः सारं यथा हेम पुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तथैतत् सारमुद्धृतम् सर्वपापापहमिदं चतुर्वेद समन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं माते। इदं भक्ताय दातव्यं श्रद्धानास्तिकाय च नाश्रद्धानरूपाय नास्तिकायाजितात्मने यश्चाभ्यसूयते देवं कारणात्मान्मीश्वरं सा कृष्ण नरकं याति सा पूर्वैः सात्मजैः। इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम्। यं ज्ञात्वान्तकाले अपि गच्छेत् परमां गतिं पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम्। इदं ब्रह्मा पुरा कृत्वा सर्वलोके पितामह सर्वस्तवानां राजत्वे दिव्यानां संकल्पयते। तदा प्रभृति चैवायमीश्वरस्य महात्मना स्तवराज इति ख्यातो जगत्यमर पूजिता। ब्रह्मलोकादयं स्वर्गे स्तवराजो अवतारिता यतस्तण्डी पुरा प्राप्य तेन तण्डीकृतो अभवत्। स्वर्गाच्चैवात्र भूर्लोकं तण्डिना अवतारिता। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम्। ब्रह्मणामपि यद् ब्रह्म पराणामपि यत् परं तेजसामपि यत् तेजस्तपसामपि यत् तपः शान्तानामपि या शान्तो दुतीनामपि या दुती दान्तानामपि यो दान्तो धीमतामपि या च धीय देवानामपि यो देव ऋषीणामपि यस्त्रुवसि यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रा प्रभा प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणम्। यतो लोका संभवन्ति न भवन्ति यथा पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसा अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु। यच्छ्रुत्वा मनुजव्याघ्रा सर्वान् कामानुवाप्स्यसि। स्तोत्रम् स्थिरा स्थाणु प्रभुर्भीमा प्रवरो वरदो वरा सर्वात्मा सर्वविख्याता सर्वा सर्वकरो भवा जटी चरमी शिखंडी चा सर्वांग सर्वभावना हरश्च हरिणाच सर्वभूत हरा प्रभु। प्रवृत्तिश्च निवृत्तिश्च नियता शाश्वतो ध्रुवा। शमशानवासी भगवान खचरो गोचरो अर्दना। अभिवाद्यो महाकर्मा तपस्वी भूत भावना। उन्मत्त वेश प्रच्छन्ना सर्वलोके प्रजापति। महारूपो महाकायो वृषरूपो महायशा। महात्मा सर्वभूतात्मा विश्वरूपो मानो। लोकपालो अंतरहितात्मा प्रसादो हयगर्दभी। पवित्रं चामाश्चैव नियमो नियमाश्रिता। सर्वकर्माश्रयं भूत आदिरादिकरो विनिधि। सहस्राक्षो विशालाक्षा सोमो नक्षत्र साधका। चंद्रा सूर्या शनि केतुर्ग्रहो ग्रहपतिर्वरा। अत्रिरत्र्या नमस्कर्ता मृगवाणार्पणो अनघा। महातपा घोरतपा अधीनो दीन साधका। संवत्सरे करो मंत्रा प्रमाणं परमं तपा। योगी योज्यो महाबीजो महारेता महाबला। सुवर्णरेता सर्वज्ञा सुबीजो बीजवाना। दश बाहुस्त्वा निमिषो नीलकंठ उमापति। विश्वरूपा स्वयं श्रेष्ठो बलवीरो अबलोगणा। गणकर्ता गणपतिर्दिग्वासा काम एव च। मंत्रवित परमो मंत्रा सर्वभाव करो हरा। कमंडलुधरो धन्वी बाणहस्ता कपालवान। असनी शतग्नि खंगी पट्टिसी चायुधीमान। ध्रुवहस्ता सुरूपश्च तेजस्तेजस्करो निधि। उष्णीषी च सुवक्त्रश्च उदग्रो विनयतस्तथा। दीर्घश्च हरिकेशश्च सुतीर्था कृष्ण एव च। शृगालरूपा सिद्धार्थो मुण्डा सर्वशुभङ्करा। अजश्च बहुरूपश्च गन्धधारी कपर्दपि। ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वसायी नभस्थला। त्रिजटी चीरवासाश्च रुद्रा सेनापतिर्विभु। अहश्चरो नक्तञ्चरस्तिग्ममन्योः सुवर्चसा। गजः दैत्यः कालो लोकधाता गुणाकरा। सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृता। कालयोगी महानादा सर्वकामश्चतुष्पथा। निशाचरा प्रेतचारी भूतचारी महेश्वरा। बहुभूतो बहुधरा सर्वानुर्मितो गति। नृत्य प्रियो नित्य नरतो नर्तका सर्वलालसा। घोरो महातपा पाशो नित्यो गिरिरो नभा। सहस्त्रहस्तो विजयो व्यवसायो हेतन्द्रिता। अधर्षणो दर्शनात्मा यज्ञः कामनाशका। दक्षयागापारी च सुसहो मध्यमस्तथा। तेजो अपहारी बला मुदितो अर्थो अजितो वरा गंभीर घोषो गंभीरो गंभीर बलवाना न्यग्रोध रूपो न्यग्रोधो वृक्षकर्ण स्थितिर्विभु सुतीक्ष्ण दशनश्चैव महाकायो मानना विश्वक्सेनो हरिर्यज्ञा संयुगा पीडवाहना तीक्ष्णतापश्च हरयश्च साया कर्म कालविते विष्णु प्रसादितो यज्ञा समुद्रो वडवा मुखा हुतासन सहायश्च प्रशान्तात्मा हुतासना उग्रतेजा महातेजा जन्यो विजय कालविते ज्योतिषामयनं सिद्धि सर्वविग्रह च शिखी मुंडी जटी ज्वाली मूर्तिजो मूर्धको बली वेणवी पणवी ताली खली काल घटम घटा नक्षत्र विग्रह मतिर्गुण बुद्धिर्लयो अगमा प्रजापतिर्विश्वबाहुर्विभागा सर्वगोमुखा विमोचना सुसरणो हेण कवचोद्भवा मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतूरे निनादी च सर्वातोदे परिग्रह व्याल रूपो गुहावासी गोमाली तरंगविते त्रिदशस्त्री कालद्रक कर्म सर्वबंध विमोचना वंदनस्त्व सुरेन्द्राणां युधि शत्रु विनाशना सांख्य प्रसादो दुर्वासा सर्वसाधु निसेविता प्रस्कंदनो विभागज्ञो अतुल्यो यज्ञ विभागविते सर्ववासा सर्वचारी दुर्वासा वासो अमरा हेमो हेम करो यज्ञ सर्वधारी धरोत्तमा लोहिताक्षो महाक्षश्च विजयाक्षो विशारदा संग्रहो निग्रह करता सर्पचैर निवासना मुख्यो अमुख्यश्च देहश्च काली सर्वकामदा सर्वकाल प्रसादश्च सुबलो बलरूपदृक् सर्वकाम वरश्चैव सर्वदा सर्वतो मुखा आकाश निर्विरूपश्च निपाति हिवसा खगा रौद्र रूपो असुरादित्यो बहुरश्मि सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरा सर्ववासी श्रियावासी उपदेश करो करा मुनिरात्म निरालोका संभग्नश्च सहस्रदा पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पति उन्मादो मदना कामो यस्सद्धो अर्थ करो यशा वामदेवश्च वामश्च प्रागदक्षिणश्च वामना सिद्धयोगी महर्षिश्च सिद्धार्था सिद्धसाधका भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरश्च। कौरव्यया महासेनो विशाखश्च षष्टिभागो गवां पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन् एव च वृत्तावृत्तकरस्तालो मधुरमधुकलोचना वाचस्पत्यो वाजसनो नित्यमाश्रमपूजिता ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तं च नन्दिरनन्दिकरो हरि नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धना भगहारी नियन्ता च कालो ब्रह्मा पितामह चतुर्मुखी महालिंग चारुलिंग तथैव च लिंगाध्यक्षा सुराध्यक्षो योगाध्यक्षो युगावा बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बला इतिहासा संकल्पश्च गौतमो अथ निशाकरा दम्भो हे दम्भो वै दम्भो वश्यो वशकराकली लोककर्ता पशुपतिर्महाकर्ता नौसरा अक्षरं परमं ब्रह्म वल्लभच्छक्र एव च नीतिरे शुद्धात्मा शुद्धो मान्यो गतागता बहुप्रसादा सुस्वप्नो दर्पणो अथ त्वमित्रजिते वेदकारो मंत्रकारो विद्वान समर मर्दना महामेघ निवासी चा महाघोरो वशीकरा अग्निज्वालो महाज्वालो अतिधूम्रो हुतो अभि वृषणा शंकरो नित्यं वर्चस्वी धूमकेतना नीलस्तथाङ्गलुब्धश्च शोभनो निर्वग्रा स्वस्तिदा स्वस्ति भावश्च भागी भाग करो लघु उत्संगश्च मांगश्च मागर्वे परायणा कृष्णवर्णा सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायसा महामूर्धा महामात्रो महानेत्रो निशालया महान्तको महाकर्णो महाओष्ठस्य मानु महानासो महाकम्बुर्महाग्रीवा शमशानवाक् महावच्छा महोरस्को ह्यन्तरात्मा मृगालया लम्बनो लम्बितोष्ठस्य महामायापयोनिधि महादन्तो महादंष्ट्रो महाजीवो महामुखा महानखो महारोमा महाकोशो महाजटा प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधना स्नेहनो स्नेहनश्चैव अजितश्च महामुनि वृक्षाकारो वृक्षकेतुरनलो वायुवाहना गण्डली मेरुधामा च। देवाधिपतिरेव च अथर्वशीर्षा सामास्य ऋक्सहस्रामिते क्षणा यजुपादभुजो गुह्य प्रकाशो जंगमस्तथा अमोघार्था प्रसादश्च अभिगम्य सुदर्शना उपकारा प्रिया सर्वा कनका कांचनच्छवि नाभिर्नन्दिकरो भावा पुष्करस्थपति स्थिरा द्वादशत्रासनश्चाद्यो यज्ञो यज्ञे समाहिता नक्तं कलिश्च कालश्च मकरा कालपूजिता सगणो गणकारश्च भूतवान सारथी भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणा लोकपालस्तथा लोको महात्मा सर्वपूजिता शुक्ल त्रिशुक्ल संपन्ना शुचिर्भूत निसेविता आश्रमस्था क्रियावस्थो विश्वकर्म मतिर्वरा विशाल शाखस्ताम्रोष्ठो ह्यम्बुजाल सुनिश्चला कपिला कपिशा शुक्ल आयुश्चैव परोपरा गंधर्वो यदितिस्ताक्ष्या सुविज्ञेया सुशारदा परस्वधायुधो देवो अनुकारी सुबान्धवा तुम्बवीणो महाक्रोधे ऊर्ध्वरेता जलेशया उग्रो वंशकरो वंशो वंशनादो ह्यनन्दिता सर्वांगरूपो मायावी सुहृदो ह्यनिलो अनला बंधनो बंधकर्ता च सुबंधन विमोचना सयज्ञारी सकामारीर्महादष्टो मायुधा बहुधा निंदिता सर्वा शंकरा शंकरोधना अमरेशो महादेवो विश्वदेवा सुरारिया ऐर्बुधनो अनिलाभश्च चेकितानो हविस्तथा अजैकपाच कापाली त्रिशंकुरजिता शिवा धन्वन्तरिर्धूमकेतु स्कन्दो वैष्णवस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोदरा प्रभावा सर्वगो वायुरर्यमा सविता रवि संगुश्च विधाता च मान्धाता भूतभावना विभुर्वर्ण विभावी च सर्वकाम गुणावा पद्मनाभो महागर्भश्चन्द्रवक्त्रो अनिलो अनला बलवांश्चोपशान्तश्च पुराणा पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधा सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवा सुखासक्ता सदसत्सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरि संशया कूलहारी कूलकर्ता बहुविद्यो बहुप्रदा वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्चदा सारग्रीवो महाजतुर्लोलश्च महोषधा। सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरा सिंहनादा सिंहदृष्टा सिंहगा सिंहवाना। प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारंगो नवचक्रांगा केतुमाली सभावना। भूतालयो भूतपतिर्होरात्रमनिन्दिता वाहिता सर्वभूतानां निलयश्च विभुर्भवा। अमोघा संयतो ह्यस्रो भोजना प्राणधारणा। धृतिमान मतिमान दक्षा सत्कृतश्च युगाधिपा। गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः। बाहुश्च तथा गुहापाला प्रवेशिनां प्रकष्टारिर्मार्षो जितकामो जितेन्द्रिया। गान्धारश्च सुवासश्च तपासक्तो रतिर्नरा। महागीतो महानृत्यो ह्यप्सरो गणसेविता। महाकेतुर्महाधातुर्नैकसानुचरश्चलाः आवेदनीय आदेशा सर्वगन्ध सुखावा। तोरणस्तारणो वाता परिधि पतिखेचरा। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिका। नित्य आत्मसहायश्च देवासुरपतिः पतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणा। आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरा। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथा। शिरोहारी विमर्शश्च सर्वलक्षण लक्षिता। अच्छश्च रथयोगी च सर्वयोगी महाबला। समाम्नायो असमाम्नायस्तिस्थे देवो महारथा। निर्जीवो जीवनो मन्त्रा शुभाच्छो बहुकर्कशा। रत्न प्रभूतो रत्नांगो महार्णव निपान्वित। मूलं विशालो हेमृतो व्यक्ता व्यक्तस्तपोनिधि। आरोहणो अधिरोहश्च शीलधारी महायसा। सेनाकल्पो महाकल्पो योगो युग करो हरि। युगरूपो महारूपो महानागनोऽवधा। न्याय निर्वपणा पादा पंडितो ह्यजलोपमा। बहुमालो महामाला शशिहर सुलोचना। विस्तारो लवणा कूपस्त्रिगयुगा सफलोदया। त्रिलोचनो विषण्णांगो मणिविद्धो जटाधरा। बिन्दुर्विसर्गा सुमुखा सरा सर्वायुधा सा। निवेदना सुखा जाता सुगंधारो महाधनु। गंधपाली च भगवानुत्थाना सर्वकर्मणा। मंथानो बहुलो वायु सकला सर्वलोचना। तलस्थाला करस्थाली ऊर्ध्वसंगननो महा। छत्रं सुछत्रो विख्यातो लोका सर्वाश्रयाक्रमा। मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणा। हरे अच्छा ककुभो वज्री शतजीवा सहस्रपात् सहस्रमूर्धा देवेन्द्रा सर्वदेवमयो गुरु। सहस्रबाहु सर्वांगा शरणा सर्वलोककृते पवित्रं त्रिककुन्मन्त्रा कनिष्ठा कृष्णपिङ्गला। ब्रह्मदण्ड विनिर्माता शतग्निपाश शक्तिमान पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवा। गभस्तिर्ब्रह्मकृद ब्रह्मी ब्रह्मविद ब्राह्मणो गति अनन्तरूपो नैकात्मा तिग्मतेजा स्वयंभुवा। ऊर्ध्वगात्मा पशुपतिर्वा तरंगा मनोजवा चंदनी पद्मनालाग्रा सुरभ्योत्तरणो नरा। कर्णिकार महासृग्वी नीलमौली पिनाकधृते उमापतिर्उमाकान्तो जाह्नवी धृतमाधवा। वरो वराहो वरदो वरेण्या सुमासना महाप्रसादो दमना शत्रुवा श्वेत पिंगला। पीतात्मा परमात्मा च प्रेतात्मा प्रधान धृते सर्वपार्श्व मुखस्त्रेच्छो धर्म साधारणो वरा। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरा साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृता। व्यासा सर्गा सुसंक्षेपो विस्तरा परयो नरा। ऋतु संवत्सरो मासा पच्छा संख्या समापना। कला काष्ठा लवा मात्रा मुहूर्ता छपाछणा। विश्वक्षेत्रं प्रजाबीजं लिंगमाद्यस्तु निर्गमा। सद सद व्यक्तं व्यक्तं पिता माता पितामहा। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। निर्वाणं ह्लादनश्चैव ब्रह्मलोका परागति। देवासुर विनिर्माता देवासुर परायणा। देवासुर गुरुर्देवो देवासुर नमस्कृता। देवासुर मामात्रो देवासुर गणाश्रया। देवासुर गणाध्यक्षो देवासुर गणाग्रणी है। देवातिदेवो देवर्षि देवासुर वरप्रदा। देवासुरेश्वरो विश्वो देवासुर महेश्वरा। सर्वदेवमयो अचिन्त्यो देवतात्मा आत्मसंभवा। उद्वित त्रिविक्रमो वैद्यो विरजो नीरजो अमरा। ईड्यो अस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभा। विबुधो अग्रवरा सूक्ष्मा सर्वदेवस्तपोमया। संयुक्ता शोभनो वज्री प्रासानां प्रभोऽव्यया। गुहाकान्तो निजा सर्गा पवित्रं सर्वपावना। शृङ्गी शृङ्गप्रियो बभ्रुव राजराजो निरामया। अविरामा सुरगणो विरामा सर्वसाधना ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसा। स्थावराणां पतिश्चैव नियमेन्द्रियवर्धना सिद्धार्था सिद्धभूतार्थो अचिन्त्या सत्यव्रता शुचि। व्रताधिपा परं ब्रह्म भक्तानां परमागति विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा। एवमेतत् पठन्ते या एकभक्त्या तु शङ्करम् या गति सांख्ययोगानां प्रजते तां गतिं तदा। स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद भक्ता प्राप्नुयादीप्सितं फलम्। स्वर्गमारोग्यमायुष्यं धन्यं वेदेन संमितं नास्य विघ्नं विकुर्वन्ति दानवा यच्छ राक्षसाः। पिशाचाया तु दानवा गुह्यका भुजगापि या पठेत शुचि पार्थ ब्रह्मचारी जितेन्द्रिया। अभग्नयोगो वर्षं तु सोऽश्वमेध फलं लभेत। इति श्री महाभारते अनुशासन पर्वणि श्री शिव सहस्रनाम स्तोत्रं संपूर्ण।